పితృదేవతల యొక్క ప్రాశస్త్యాన్ని బోధించేటువంటి పితృస్తోత్రాన్ని మనం ఇప్పుడు ఆచార్యముఖత పారాయణ చేసుకుందాం. అథ శ్రీ గారుడే మహాపురాణే ఆచారకాండే రుచికృత పితృస్తోత్రం రుచిరువాచ నమస్యేహం పితॄన్ భక్త్యా ये वसन्त्यधिदेवताः देवैरपि हि तर्प्यन्ते ये श्राद्धेषु स्वधोत्तरैः नमस्तेऽहं पितॄन् स्वर्गे ये तर्प्यन्ते महर्षिभिः श्राद्धैर्मनोमयैर्भक्त्या भुक्तिमुक्तिमभीप्सुभिः नमस्तेऽहं पितॄन् स्वर्गे सिद्धाः सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैः सकलैः उपहारैरनुत्तमैः नमस्तेऽहं पितॄन् भक्त्या येच्यन्ते गुह्यकैर्दिवि तन्मयत्वेन वाञ्छद्भिः ऋद्धिमात्यन्तिकीं पराम् नमस्तेऽहं पितॄन् मर्त्यैः अर्च्यन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्टा लोकपुष्टिप्रदायिनः नमस्तेऽहं पितॄन् विप्रैः अर्च्यन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्राजापत्यप्रदायिनः नमस्तेऽहं पितॄन् ये वै तर्प्यन्तेरण्यवासिभिः वन्यैः श्राद्धैर्यताहारैः तपो निर्धूतकल्मषैः नमस्तेऽहं पितॄन् विप्रैः नैष्ठिकैर्धर्मचारिभिः ये संयतात्मभिर्नित्यम् संतर्प्यन्ते समाधिभिः नमस्तेऽहं पितॄन् श्राद्धैः राजन्यास्तत्
तर्पयन्ति यान् राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिवत् कव्यैरशेषैर्विधिवत् लोकद्वयफलप्रदान् लोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्यैः नमस्येऽहं पितॄन् वैश्यैः अर्च्यन्ते भुवि ये सदा अर्च्यन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यम् स्वकर्माभिरतैर्नित्यम् पुष्पधूपान्नवारिभिः पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः शूद्रैरपि च भक्तितः सन्तर्प्यन्ते जगत्कृत्स्नम् सन्तर्प्यन्ते जगत्कृत्स्नम् नाम्नाख्याताः सुकालिनः नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् श्राद्धे नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरैः पाताले ये महासुरैः सन्तर्प्यन्ते सुधाहाराः सन्तर्प्यन्ते सुधाहाराः यक्तदम्भमदैः सदा त्यक्तदम्भमदैः सदा नमस्येऽहं पितॄन् श्राद्धैः नमस्येऽहं पितॄन् श्राद्धैः अर्च्यन्ते ये रसातले अर्च्यन्ते ये रसातले भोगैरशेषैर्विधिवत् भोगैरशेषैर्विधिवत् नागैः कामानभीप्सुभिः नागैः कामानभीप्सुभिः नमस्येऽहं पितॄन् श्राद्धैः नमस्येऽहं पितॄन् श्राद्धैः सर्पैः सन्तर्पितान् सदा सर्पैः सन्तर्पितान् सदा तत्रैव विधिवन्मन्त्र तत्रैव विधिवन्मन्त्र भोगसम्पत्समन्वितैः भोगसम्पत्समन्वितैः पितॄन् नमस्ये निवसन्ति साक्षात् पितॄन् नमस्ये निवसन्ति साक्षात् ये देवलोकेऽथ महीतले वा ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारिपूज्याः तथान्तरिक्षे च सुरारिपूज्याः ते वै प्रतीच्छन्तु मयोपनीतम् ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन् नमस्ये परमार्थभूताः पितॄन् नमस्ये परमार्थभूताः ये वै विमाने निवसन्त्यमूर्ताः ये वै विमाने निवसन्त्यमूर्ताः यजन्ति जानस्तमलैर्मनोभिः यजन्ति यानस्तमलैर्मनोभिः योगीश्वराः क्लेशविमुक्तिहेतून् योगीश्वराः क्लेशविमुक्तिहेतून् पितॄन् नमस्ये दिवि ये च मूर्ताः पितॄन् नमस्ये दिव्ये च मूर्ताः स्वधा भुजः काम्यफलाभिसन्धौ स्वधा भुजः काम्यफलाभिसन्धौ प्रदानशक्ताः सकलेप्सितानाम् प्रधानशक्ता सकलेप्सितानां विमुक्तिदायेनभिसंहितेषु विमुक्तिदायेनभिसंहितेषु तृप्यन्तु तेऽस्मिन् पितरः समस्ताः तृप्यन्तु तेऽस्मिन् पितरः
पितरः समस्ताः इच्छावतां ये प्रदिशन्ति कामान् इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा सुरत्वमिन्द्रत्वमितोऽधिकं वा गजाश्वरत्नानि महागृहाणि गजाश्वरत्नानि महागृहाणि सोमस्य ये रश्मिषु येऽर्कबिम्बे सोमस्य ये रश्मिषु येऽर्कबिम्बे शुक्ले विमाने च सदा वसन्ति शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः गन्धादिना पुष्टिमितो व्रजन्तु गन्धादिना पुष्टिमितो व्रजन्तु येषां हुतेऽग्नौ हविषा च तृप्तिः येषां हुतेऽग्नौ हविषा च तृप्तिः ये भुञ्जते विप्रशरीरसंस्थाः ये भुञ्जते विप्रशरीरसंस्थाः ये पिण्डदानेन मुदं प्रयान्ति ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः तृप्यन्तु तेऽस्मिन् पितरोन्नतो यैः ये खड्गमांसेन सुरैरभीष्टैः ये खड्गमांसेन सुरैरभीष्टैः कृष्णैस्तिलैर्दिव्यमनोहरैश्च कृष्णैस्तिलैर्दिव्यमनोहरैश्च कालेन शाकेन महर्षिवर्यैः कालेन शाकेन महर्षिवर्यैः सम्प्रीणितास्ते मुदमत्र यान्तु सम्प्रीतास्ते मुदमत्र यान्तु कव्यान्यशेषाणि च यान्यभीष्टानि कव्यान्यशेषानि च यान्यभीष्टानि अतीव तेषां मम पूजितानाम् अतीव तेषां मम पूजितानां तेषां च सान्निध्यमिहास्तु पुष्पा तेषां च सान्निध्यमिहास्तु पुष्पा गन्धाम्बुभोज्येषु मया कृतेषु गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतेर्चाम् दिने दिने ये प्रतिगृह्णतेर्चाम् मासान्तपूज्या भुवि ज्येष्ठकासु मासान्तपूज्या भुवि येष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्याः ये वत्सरान्तेऽभ्युदये च पूज्याः प्रयान्तु ते मे पितरोऽत्र तुष्टिम् प्रयान्तु ते मे पितरोऽत्र तुष्टिम् पूज्याद्विजानां कुमुदेन्दुभासः पूज्याद्विजानां कुमुदेन्दुभासः ये क्षत्रियाणां ज्वलनार्कवर्णाः ये क्षत्रियाणां ज्वलनार्कवर्णाः तथा विशां ये कनकावदाताः तथाविशां ये कनकावदाताः नीलीप्रभाशूद्रजनस्य ये च नीलीप्रभाः शूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्धा तेऽस्मिन् समस्ता मम पुष्पगन्धा धूपाम्बुभोज्यादिनिवेदनेन धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिम् तथाग्निहोमेन च यान्ति तृप्तिम्
सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देवपूर्वाण्यभितृप्तिहेतोः ये देवपूर्वाण्यभितृप्तिहेतोः अश्नन्ति कव्यानि शुभाहृतानि अश्नन्ति कव्यानि शुभाहृतानि तृप्ताश्च ये भूतिसृजो भवन्ति तृप्ताश्च ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरांस्तथोग्रात् रक्षांसि भूतान्यसुरांस्तथोग्रात् निर्नाशयन्तु त्वशिवं प्रजानाम् नाशयन्तु त्वशिवं प्रजानाम् आद्यासुराणाममरेश पूज्याः आद्यासुराणाममरेश पूज्याः तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निष्वात्ता बर्हिषदः अग्निष्वाप्ता बर्हिषदः आज्यपाः सोमपास्तथा आज्यपाः सोमपास्तदा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया पितरस्तर्पिता मया अग्निष्वात्ताः पितृगणाः अग्निष्वाप्ता पितृगणाः प्राचीं रक्षन्तु मे दिशम् प्राचीं रक्षन्तु मे दिशम् तथा बर्हिषदः पान्तु तथा बर्हिषदः पान्तु यां यां मे पितरः सदा यां यां मे पितरः सदा प्रतीचीमाज्यपास्तद्वत् प्रतीचीमाज्यपास्तद्वत् उदीचीमपि सोमपाः उदीचीमपि सोमपाः रक्षो भूतपिशाचेभ्यः रक्षो भूतपिशाचेभ्यः तथैवासुरदोषतः तथैवासुरदोषतः सर्वतः पितरो रक्षाम् सर्वतः पितरो रक्षाम् कुर्वन्तु मम नित्यशः कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यः विश्वो विश्वभुगाराध्यः धर्मो धन्यः शुभाननः धर्मो धन्यः शुभाननः भूतिदो भूतिकृद्भूतिः भूतिदो भूतिकृद्भूतिः पितॄणां ये गणानवा पितॄणां ये गणानवा कल्याणः कल्यदः कर्ता कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यः कल्यतराश्रयः कल्यता हेतुरनघ्नः कल्यता हेतुरनघ्नः षडिमेते गणाः स्मृताः षडिमेते गणाः स्मृताः वरो वरेण्यो वरदः वरो वरेण्यो वरदः तुष्टिदः पुष्टिदस्तथा पुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता विश्वपाता तथा धाता सप्तैते च गणाः स्मृताः सप्तैते च गणाः स्मृताः महान् महात्मा महितः महान् महात्मा महितः महिमावान् महाबलः महिमावान् महाबलः गण
गणाः पञ्च तथैवैते गणाः पञ्च तथैवैते पितॄणां पापनाशनाः पितॄणां पापनाशनाः सुखदो धनदश्चान्यः सुखदो धनदश्चान्यः धर्मदोऽन्यश्च भूतिदः धर्मदोऽन्यश्च भूतिदः पितॄणां कथ्यते चैव पितॄणां कथ्यते चैव तथा गणचतुष्टयम् तथा गणचतुष्टयम् एकत्रिंशत् पितृगणाः एकत्रिंशत् पितृगणाः यैर्व्याप्तमखिलं जगत् यैर्व्याप्तमखिलं जगत् त एवात्र पितृगणाः तदेवात्र पितृगणाः तुष्यन्तु च मदाहितात् तुष्यन्तु च मदाहितात् मार्कण्डेय उवाच मार्कण्डेय उवाच एवं तु स्तुवतस्तस्य एवं तु स्तुवतस्तस्य तेजसो राशिरुच्छ्रितः तेजसो राशिरुच्छ्रितः प्रादुर्बभूव सहसा प्रादुर्बभूव सहसा गगनव्याप्तिकारकः गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहत्तेजः तद्दृष्ट्वा सुमहत्तेजः समाच्छाद्य स्थितं जगत् समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा जानुभ्यामवनीं गत्वा रुचिस्तोत्रमिदं जगौ रुचिस्तोत्रमिदं जगौ रुचिरुवाच रुचिरुवाच अर्चितानाममूर्तानाम् अर्चितानाममूर्तानां पितॄणां दीप्ततेजसाम् पितॄणां दीप्ततेजसा नमस्यामि सदा तेषाम् नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् ध्यानिनां दिव्यचक्षुषा इन्द्रादीनां च नेतारः इन्द्रादीनां च नेतारः दक्षमारीचयोस्तथा दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषाम् सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् तान् नमस्यामि कामदान् मन्वादीनां च नेतारः मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा सूर्याचन्द्रमसोस्तथा तान् नमस्याम्यहं सर्वान् तान् नमस्याम्यहं सर्वान् पितॄनप्युदधावपि पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च नक्षत्राणां ग्रहाणां च वायुवग्न्योर्नभसस्तथा वायुवग्न्योर्नभसस्तथा या वा पृथिव्योश्च तथा या वा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय प्रजापतेः कश्यपाय सोमाय वरुणाय च सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यः नमो गणेभ्यः सप्तभ्यः तथा लोकेषु सप्त
सप्तसु तथा लोकेषु सप्तसु स्वायम्भुवे नमस्यामि स्वायम्भुवे नमस्यामि ब्रह्मणे योगचक्षुषे ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा योगमूर्तिधरांस्तथा नमस्यामि तथा सोमम् नमस्यामि तथा सोमम् पितरं जगतामहम् पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् नमस्यामि पितॄनहम् अग्निसोममयं विश्वम् अग्निसोममयं विश्वम् यत एतदशेषतः यत एतदशेषतः ये च तेजसि ये चैते ये च तेजसि ये चैते सोमसूर्याग्निमूर्तयः सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः प्रसीदन्तु स्वधा भुजः इति श्रीगारुडे महापुराणे श्रीगारुडे महापुराणे आचारकाण्डे आचारकाण्डे रुचिकृता पितृस्तोत्रम् पितृस्तोत्रम् సంపూర్ణం సంపూర్ణం. ఈ విధంగా రుచి ప్రజాపతి తను తదుపరి సృష్టిని ఎలా చేయాలి అనే ఒక అయోమయ స్థితిలో ఉండేటువంటి సందర్భంలో ఆ పరమాత్మ యొక్క దివ్యానుగ్రహం చేత ఈ స్తోత్రాన్ని తను చేశాడు. ఈ స్తోత్రాన్ని చెబుతూ పితృదేవతల్ని ఎవరెవరు ఆరాధిస్తారు అనే ఒక సంఖ్యను కూడా చెబుతూ పితృదేవతలని స్వర్గంలో దేవతలు ఆరాధిస్తారు, అలాగే గుహ్యకులు వన్యులు అనగా వనంలో ఉండేటువంటి వనాశ్రమ వానప్రస్థులు ఎవరైతే ఉంటారో వారు కూడా పితృదేవతలను ఆరాధిస్తారు. అంటే పితృదేవతల ఆరాధన ఇది బ్రహ్మచారులకి లేకపోతే గృహస్థులకి ఇంత మాత్రమే సీమితం కాదు, అందరూ కూడా పితృదేవతలను ఆరాధించవచ్చు. సకల వర్ణులు బ్రాహ్మణ వైశ్య శూద్ర ఎవరైనా సరే పితృదేవతలను ఆరాధించవచ్చు. అలాగే పాతాళంలో ఉండేటువంటి రాక్షసులైన సర్పదేవతలైన వీరు కూడా ఆరాధిస్తారు. ఎలా ఆరాధిస్తారు అని చెబుతూ వనంలో ఉండేటువంటి వన్యులు అనగా వానప్రస్థంలో ఉండేవారు, వారి దగ్గర బియ్యం ఉండదు, అలాగే నువ్వులు కూడా ఉండొచ్చు లేకపోతే ఉండలేకపోవచ్చు. ఇక్కడ స్తోత్రంలో చెబుతారు వన్యైహి, వనంలో దొరికినటువంటి ఏ పదార్థాన్నైనా సరే భక్తితో సమర్పిస్తే చాలు, పితృదేవతలు భక్తితో సమర్పించిన ప్రతి పదార్థాన్ని కూడా స్వీకరించి వారిని ఉద్ధరిస్తారు. అందుకు ఉదాహరణగా మనం చెప్పుకోవచ్చు, బ్రహ్మాండ పురాణంలో వెంకటాచల మహాత్మ్యంలో మాధవుడు తన దగ్గర ఏమీ లేదు, అందుకోసం మట్టితో పిండాన్ని చేసి ఆ పిండాన్ని పితృదేవతలకి సమర్పించాడట. ఆ ప్రభావంతో ఎంతో పుణ్యాన్ని పొంది ఈ వెంకటాచలాన్ని ఎక్కేటువంటి అనగా వెంకటాచలానికి క్షేత్రానికి వచ్చేటువంటి అధికారాన్ని పొందాడు అనే విషయాన్ని మనం అక్కడ తెలుసుకున్నాము. అలాగే ఈ పితృదేవతల ద్వారా మనం ఎటువంటి అభీష్టాలను పొందొచ్చు అంటే ఇహలోకంలో ఏదో ధనధాన్యాదులు వీటిని పొందొచ్చు, అంత మాత్రం కాదు పరాం విద్యాం అనగా రెండు రకమైనటువంటి విద్య, ఒకటి పరవిద్య మరొకటి అపర విద్య అంటారు. పరవిద్య ఏది అపర విద్య ఏది అంటే ఋగ్వేదాదులు అని చెప్పుకోవచ్చు. పరవిద్య ఏది అంటే యా విద్య సా విముక్తయే,
ఏదైతే మోక్ష కారకమో అటువంటి విద్యని పరవిద్య అని పిలుస్తారు. ఈ పితృదేవతల్ని ఆరాధించే వారికి ఆ పరవిద్య అనేది ఆ పితృదేవతల ప్రసాదం ద్వారా వారికి కలుగుతుంది అని చెబుతూ, అలాగే ఈ పితృదేవతల్ని ఎవరు ఎప్పుడెప్పుడు ఆరాధించవచ్చు అంటే దినే దానికి ఒక తిథి కానీ ఇటువంటి ఏ నియమాలు లేవు, ప్రతిరోజు ఆరాధించవచ్చు. ఎలాగంటే బ్రహ్మయజ్ఞాదులు చేస్తూ చివరికి పితృదేవతలకి తర్పణం చేయడం, అలాగే మాసాంతే మాసం యొక్క చివర అనగా అమావాస్యాది తిథుల నాడు, అలాగే షణ్ణవతి శ్రాద్ధాలు, అలాగే గ్రహణాలు లేకపోతే పర్వకాలాలు, ప్రతి మాసంలో జరిగేటువంటి సంక్రమణాలు, ఇటువంటి అన్ని సందర్భాల్లో కూడా మనం పితృదేవతలను ఆరాధించవచ్చు. ఈ పితృదేవతల ఆరాధన ద్వారా ఎటువంటి అభీష్టాలను మనం పొందొచ్చు అంటే సురేంద్ర పూజ్యత్వం అనగా ఇంద్ర పదవి కావాలన్న వారు కూడా పితృదేవతలను ఆరాధించిన తర్వాతే ఆ పితృదేవతల ఆరాధన మహాత్మ్య పుణ్య ఫలంగా ఆ ఇంద్ర పదవిని పొందొచ్చు. ఈ దేవతలు ఎవరో కాడు, దేవానామపి దేవతాహ. మొట్టమొదటి చతుర్ముఖ బ్రహ్మ మొదటి సంతానంగా పితృదేవతలని పిలుస్తారు. అటువంటి పితృదేవతలని రుచి ప్రజాపతి దీర్ఘంగా తను స్తోత్రం చేశాడు. స్తోత్రం చేసి వారి అనుగ్రహం చేత తదుపరి సృష్టి కార్యక్రమాన్ని కావించాడు అనే విషయాన్ని ఈ స్తోత్రంలో తెలిపారు. ఇటువంటి పితృస్తోత్రాన్ని చక్కగా పారాయణ చేసుకున్నాం.